इति। एवं धृतराजन् इति शब्दः धृतराजन् इति शब्दस्य धृतराज्ञः अपत्यं धार्तराज्ञः इति। धृतराजन् इति शब्दः अत्रापि एवमस्ति। धृतराजन् इति शब्दः अण् प्रत्ययः, धृतराजन् इति शब्दात् अण् भवति। अत्र धृतराजन् इति शब्दात् अण् भवति चेत् किं भवति? धृतराजन् पुनः एवम् अकारस्य लोपः धृतराजन् धृतराज्ञ धृतराज्ञः इति रूपम्। आदिवृद्धि धार्तराज्ञः इति रूपं भवति। तत्रापि जकार अकारस्य अस्मिन् सूत्रे शपूर्व इति किमर्थम् उक्तम् इति प्रश्नः। शपूर्वो यो अन् इति किमर्थम् उक्तम्? तर्हि अन्यत्र यत्र अनुभवति तत्र तु किं न भवेत् इति, तत्र तु अयं लोपः न भवेत् इत्युक्ते अकारलोपः न भवेत् इति दर्शयितुं तत्र सूत्रे शपूर्व इति। यदा साम्नः अपत्यं पश्यतु, सामन् इति कश्चन, साम्नः अपत्यम् इत्यत्र तत्र साम्नः इति रूपं न भवति, तत्र सामनः इति भवति। किमर्थं? तत्र अनः पूर्वं षकारः नास्ति, तत्र मकारः अस्ति। मूलशब्दः सामन् शब्दात् अण्, साम्नः अपत्यम् इत्यर्थे, तत्र पश्यतु, तत्र षकारः नास्ति, शपूर्वत्वं नास्ति, तेन कारणेन तत्र अकारस्य लोपः नास्ति। तर्हि शपूर्वत्वं यत्र अस्ति तत्रैव अकारस्य लोपः भवेत्। अन्यत्र व्यावृत्तिनिमित्तं सूत्रे शपूर्व इति शब्दस्य प्रयोगः कृतः। तेन किं नास्ति? सामन् इति शब्दस्य तत्र किं न भवति? अनः अकारस्य लोपः न भवति। एवं सामन् अण् सामनः इति रूपं भवति, साम्नः इति रूपं न भवति, सामनः इति भवति। साम्नः अपत्यं सामनः इति भवति। अणि किम् इति प्रश्नः। अणि किम्? अण् प्रत्यये परे इति किमर्थं? तस्यापि उत्तरम् उक्तम्। अण् प्रत्यये परे इति किमर्थं? तत्र ताक्षण्यः इति प्रत्युदाहरणं दत्तम्। ताक्षण्यः इत्युक्ते तक्षणः अपत्यम्। इत्यर्थे अपरमपि ण्यप्रत्ययान्तोऽपि शब्दः अस्ति, ण्यप्रत्ययः अपि भवति। सेनान्तलक्षणकारिभ्यश्च इति सूत्रम्। सेनान्तलक्षणकारिभ्यश्च इति सूत्रम्। सेनान्तलक्षणकारिभ्यश्च इति सूत्रेण किं भवति? ण्यप्रत्ययः भवति। तर्हि तक्षण शब्दात् ण्यप्रत्ययः भवति। तत्र पश्यतु, अण् प्रत्ययः नास्ति, अपत्यार्थः अस्ति परन्तु अण् नास्ति, अण् प्रत्ययः परे नास्ति। तेन तक्षण इति शब्दात् किं भवति? तक्षण इति शब्दात् ण्यप्रत्ययः भवति। ण्यप्रत्यये नकारः इत् या इति अवशिष्यते। तक्षण या, नित्तस्ति इति आदिवृद्धि, ताक्षण या, नकारस्य णत्वं, ताक्षण या, ताक्षण्य इति रूपं भवति, ताक्षण्यः इति रूपं भवति। तत्र अकारस्य लोपः न भवेत्, कारणम् अण् प्रत्ययः परे शपूर्वत्वमस्ति, परन्तु अण् प्रत्ययः नास्ति। तत्र यत्र अण् प्रत्ययः परे भवति तत्रैव अकारस्य लोपः भवेत्, अन्यत्र न भवेत् इति दर्शयितुम् आचार्यः सूत्रे अणि इति पदस्य प्रयोगः कृतः। तदभवत्। इदानीं ताक्षण्यः अपि अभवत्। वयम् अग्रे गच्छामः। क्षत्राद्घः इति सूत्रम्। क्षत्राद्घः, क्षत्रियः इति उदाहरणं। क्षत्रियः तत्र पश्यतु, अपत्ये इति शेषः,
अर्थात् अपत्ये अर्थे किम् अस्ति सूत्रार्थः कथं भवति क्षत्रशब्दात् अपत्ये अर्थे खप् प्रत्ययः स्यात् इति सूत्रार्थः तत्र पूर्णसूत्रार्थः न दत्तः तेन अस्माभिः करणीयं क्षत्रशब्दात् किं भवति क्षत्रशब्दात् अपत्ये अर्थे क्षत्रशब्दात् अपत्ये अर्थे खप् प्रत्ययः भवति ग्रेट तर्हि अग्रे गच्छामः मम मम विद्युत् आगता इति अहं क्षत्र शब्दात् खप् प्रत्ययः खप् प्रत्ययस्य क्षत्र शब्दस्य रक्षकः इत्यर्थः क्षप् प्रत्ययस्य रक्षकः इत्यर्थः तर्हि तत्र क्षत्र ख इय इ आदेशः भवति ख इत्यस्य आयने ईनीयः पटकचकां प्रत्ययादीनाम् इति ईय आदेशः भवति ईय आदेशः भवति चेत् क्षत्र ईय आदिवृद्धि भवति क्षात्र क्षात्र ईय क्षात्रिय इति भवति क्षात्रिय सुप्रत्ययऋत्वे विसर्गे क्षम्यताम् एकनिमेषः खप् प्रत्ययः अस्ति खलु खप् प्रत्ययः अस्ति खप् प्रत्ययः इति कृत्वा आदिवृद्धिः न भवति क्षत्रियः इति मम मनसि अपरं रूपम् आगतं मनसि तद् मिक्स् अभवत् कारणं क्षात्रिः इत्यपि रूपम् अस्ति अग्रे तत्र पश्यतु क्षात्रिः अन्यः इति तद्वयं मिक्स् अभवत् क्षात्रिः अन्यः इति तत्र किमस्ति यदा तत्र क्षत्रशब्दात् शूद्रायां जाता इति समानजाति नास्ति शूद्रायां जाता इत्यर्थे समानजातीयत्वम् अत्र अस्ति अत्र यत्र समानजातीया नास्ति अर्थात् क्षत्रियः परन्तु तस्य पत्नी शूद्रा तर्हि तस्यां जातः क्षत्रियः न भवति सः भवति क्षात्रिः भवति सः क्षत्रियः न भवति तर्हि तदेव तत्र क्षात्रिः अन्यः टेक्स्ट मध्ये पश्यतु क्षात्रिः अन्यः तर्हि तत्र क्षत्रशब्दात् इञ् प्रत्ययः इञ् प्रत्ययः भवति क्षत्र इञ् यकारलोपः तर्हि आदिवृद्धि क्षात्र इ यस्येति च इति अकारलोपः क्षात्रि इति रूपं भवति क्षात्रिः इति क्षत्रार्धः क्षात्रिः अन्यः तत्र पश्यतु मनोरमायां किमपि अस्ति वा इति पश्यामः क्षात्रिः अन्यः क्षत्रात् शूद्रादौ उत्पन्नः इत्यर्थः क्षात्रिः इत्यस्य कः अर्थः क्षत्रात् शूद्रादौ उत्पन्नः इत्यर्थः इति अग्रिमं सूत्रं कुलाद्खः इति सूत्रं कुलशब्दः
कुलशब्दात् अपत्यार्थे तत्र किं भवति कुलशब्दात् प्रत्ययः भवति। कुलीनः इति उदाहरणं। कुलीनः अर्थात् कुलशब्दात् अपत्यार्थे किं भवति खप् प्रत्ययः भवति। खप् प्रत्ययः खस्य ईनादेशः भवति। कस्य ईनादेशः भवति आयनेयनीयानाम् इति सूत्रेण ख इत्यस्य स्थाने ईन इति आदेशः। ईन कुल ईन कुले जातः कुलस्य अपत्यम् अर्थात् तत्र कुलस्य अपत्यम् इति कुले जातः इत्याद्यर्थे किं भवति कुलस्य अपत्यम् इत्यर्थे कुलीनः कुल ख ख प्रत्ययस्य स्थाने ईन आदेशः कुल ईन यस्य च इति अकारलोपः कुल ईन कुलीन इति कुलीनः इति शब्दः सुप्रत्ययस्य रुत्वे विसर्गे कुलीनः इति रूपं भवति। तदन्तादपि यदा कुलशब्दादपि भवति कुलशब्दः यस्य अन्ते भवति तस्मादपि किं भवति अयं खप् प्रत्ययः भवति। तत्र अग्रिमसूत्रे तस्य लक्षणं दृश्यते। उत्तरे सूत्रे अपूर्वपदात् इति लिङ्गात् तत्र एवं सूचना अस्ति। अग्रिमे सूत्रे अपूर्वपदात् इति काचित् सूचना अस्ति। तद् आधारीकृत्य एवं भवति। तद् अग्रिमसूत्रे पश्यामः। आढ्यङ्कुलीनः इति शब्दः पश्यतु। आढ्यकुलस्य अपत्यम् इति आढ्यकुलीनः। आढ्यकुलीनः इत्युक्ते धनिकः धनिकाः धनिककुलम् इत्यर्थः। आढ्यकुलम् इत्युक्ते धनिककुलम्। आढ्यकुलीनः आढ्यकुलस्य अपत्यम् इत्यर्थे आढ्यकुलशब्दादपि खप् प्रत्ययः ईनादेशः एतत् सर्वं भूत्वा आढ्यकुलीन इति शब्दस्य व्युत्पत्तिः भवति। आढ्यकुलीनः कर्मधारय समासः अस्ति। आढ्यं च असौ कुलम्। आढ्यकुल शब्दात् कर्मधारयात् खः कुले आढ्यत्वं प्रति अकुले आढ्यत्व प्रतीतिरत्र फलम्। कुलीन शब्देन कर्मधारयेतु तद् अप्रतीतिरिति भेदः। तत्र अपूर्वपदात् अन्यतरस्याम् इति अग्रिमं सूत्रम्। अपूर्वपदात् अन्यतरस्यां यट्ठगणौ इति सूत्रम्। किं सूत्रमस्ति? अपूर्वपदात् अन्यतरस्यां यट्ठगणौ। तत्र विधेयांशः यत् प्रत्ययः अस्ति यत् अनन्तरं ठकञ् ठकञ् इति विधेयांशः यत् ठकञ् प्रत्ययः। कुलादित्येव अर्थात् पाक्षिकरूपमस्ति। पक्षे खः इति दत्तं। पूर्वतन खः अस्ति एव। कुलात् इति कुलात् इति। तर्हि सूत्रार्थं पश्यतु। कुलात् अपूर्वपदात् अन्यतरस्यां यत् ठञ्जौ। अपूर्वपदात् इत्युक्ते कुलशब्दात् यदि पूर्वं किमपि पदं नास्ति चेत् तदेव अपूर्वपदात्। एतदेव तत्र अपूर्वपदात् इत्येव तत्र प्रमाणं। कस्य? तदन्तविधेयः प्रमाणं। पश्यतु अत्र आचार्यः किं वदति? कुलशब्दात् यदि किमपि पूर्वपदं नास्ति तर्हि विकल्पेन किं भवति? किं भवति? यत् प्रत्ययः अपि भवति ठगञ् प्रत्ययः भवति। इत्युक्ते तस्य आशयः कः? यदि कुलशब्दात् पूर्वपदम् अस्ति चेत्
ख प्रत्ययः भवति इति इति अपूर्वपदमिति तत्र चिह्नं सूचना तदेव आचार्यः पूर्वसूत्रे उक्तवान् न पश्यतु अपूर्वपद उत्तरसूत्रे अपूर्वपदादिति लिङ्गात् अर्थात् आचार्यस्य आशयः एवमस्ति यत्र केवलं कुलशब्दः भवति तत्र तु यत् प्रत्ययः अपि भवति ठगञ्जप्रत्ययः अपि भवति यत्र कुलशब्दः अन्यपदस्य अन्ते भवति यदा आढ्यकुल इव तत्र तु किं भवति केवलं खप्रत्ययः एव भवति तत्र तु किं न भवति एतत् न भवति अस्तु तर्हि तत्र किम् उक्तं यत् प्रत्ययः अपि भवति अनन्तरं किं भवति ठकञ्जप्रत्ययः एकैकं पश्यामः कुलशब्दात् प्रथमं यत् प्रत्ययस्य पश्यामः कुलशब्दात् अपत्ये अर्थे अनेन सूत्रेण यत् प्रत्ययः अनेन सूत्रेण यत् प्रत्ययः तर्हि कुल यत् तद्धितेषु यत् तकारस्य लोपः या अकारलोपः यस्येति च तर्हि कुल या कुल्य इति रूपं भवति प्रथमं रूपं कुल्यः सुप्रत्ययरुत्ते विसर्गे कुल्यः कुल्यः तदनन्तरं द्वितीयमस्ति ठकञ्ज प्रत्ययान्तं ठकञ्ज तत्र किं किं भवति ठकञ्ज मध्ये तत्र कथं रूपं भवति इति पश्यतु ठक् इति भवति खलु अन्येति भागस्य लोपः भवति ठक् इति भवति अर्थात् ठकञ्ज मध्ये ञकारः इत्थ तदा पूर्वतर अकारोपि इत्थ उच्चारणार्थं तर्हि ठक् इति तिष्ठति कुल ठक् कुल कुल ठक् तर्हि तत्र किं भवति तस्य स्थाने एय इति आदेशः भवति तर्हि कुल एयक ककारः तु अस्ति एव पूर्वं कुल एयक नित् अस्ति आदिवृद्धि कौल एयक यस्येति च इति अकारलोपे कौल एयक कौलेयक इति रूपं भवति कौलेयक ठक इत्यस्य स्थाने एय भवति तर्हि कौलेयक इति कुलीनः इति रूपं तु पूर्वमेव उक्तं कुलीनः इति पूर्वमेव उक्तं कारणं तत् खप्रत्यये कुलीनः इति रूपं भवति तदभवत् पदग्रहणं किम् इति प्रश्नः तत्र प्रत्युदाहरणम् अपूर्वपद इति अपूर्व इति भागः यदि नास्ति चेत् कः दोषः इति शब्दे तत्र तत्र बहुकुल्यः तस्मिन् विषये अहम् एवं करोमि इदानीं तस्य किञ्चित् विवरणं करणीयं भवति बहुकुल्यः इति वयमेव कुर्मः एतत् एतेन श्वः आरम्भं कुर्मः इदानीं 6:30 अभवत् अहम् इदानीम् अत्र स्थगयामि